ह्रीं श्रीं क्लीं ऐं वरं अं मं हं हं सं सं तं तं पं पं जं जं जीं जीं शीं शीं द्रां द्रां द्रीं द्रीं द्रव्य द्रव्य ॐ नमो हरते भगवते श्रीमते त्रिलोकपते पार्श्वनाथ जिनेन्द्राय विजयपार्श्वनाथाय शिराभिषेकं करोमि ते स्वाहा। क्षीरेणाभिषेकं करोमि ते स्वाहा। क्षीरेणाभिषेकं करोमि ते स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं वरं अं मं हं हं सं सं तं तं पं पं जं जं जीं जीं शीं शीं द्रां द्रां द्रीं द्रीं द्रव द्रव ॐ नमो हरते भगवते श्रीमते पार्श्वनाथजिनेन्द्राय क्षीराभिषेकं करोमि ते स्वाहा। सर्वकष्टनिवारकाय पार्श्वनाथजिनेन्द्राय क्षीरेण अभिषेकं करोमि ते स्वाहा। ॐ गजचन्दनतण्डुलपुष्पः सरसुदीयसुधूपफलार्घते कमलमङ्गलकानरवाकुले। ॐ ऋषिपार्श्वनाथजिनेन्द्र क्षीराभिषेकं करोति महादीपं निर्वपामि ते स्वाहा। चंदन।